दर्शनम् देवदेवस्य दर्शनम् पापनाशनम् दर्शनम् स्वर्गसोपानम् दर्शनम् मोक्षसाधनम् दर्शनेन जिनेन्द्राणाम् साधूनाम् वन्दनेन च न चिरम् तिष्ठति पापम् छिद्रहस्ते यथोदकम् वीतराग दृष्ट्वा पद्मराग नेक जन्म कृतं पापम् दर्शनेन विनश्यति दर्शनं जिनसूर्यस्य संसारध्वान्तनाशनम् बोधनं चित्तपद्मस्य पद्मस्य समस्तार्थ दर्शनं जिनचन्द्रस्य चन्द्रस्य सद्धर्मामृतवर्षणम् जन्मदाहविनाशाय वर्धनं सुखवारिदे त्वप्रतिदर्शकाय सम्यक् त्व मुख्याश्च प्रशान्तरूपाय दिगम्बराय देवादिदेवाय नमोचिनाय चिदानन्तेकरूपाय जिनाय परमात्मने परमात्मप्रकाशाय नित्यम् शुद्धात्मने नमः अनन्तानन्त